श्री महामृत्युंजय स्तोत्रम्। ओम अस्य श्री महामृत्युंजय स्तोत्र मंत्रस्य श्री मार्कंडेय ऋषिः अनुष्टुभ छन्दः श्री मृत्युंजयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। चंद्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलित सर्वांगं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तम् अव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। विशिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे सङ्कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने तावकस्त्वद्गतः प्राणस्त्वश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहामृत्युञ्जयाष्टकम्। ॐ मृत्युञ्जय परेशान जगदामयनाशन तव ध्यानेन देवेश मृत्युं प्राप्तोऽपि जीवति। पञ्चास्य दोर्दण्डदशाङ्घ्रिनेम दिनेश भालेन्दुयुतं गणेशैः वामाङ्गसंस्था गिरिजासमेतं वन्दे महामृत्युविनाशरूपं देवं मृत्युविनाशनं भयहरं
साम्राज्यमुक्तिप्रदम् नानाभूतगणान्वितं दिविपदैर्देवैः सदा सेवितम् अज्ञानान्धकनाशनं शुभकरं विद्यासु सौख्यप्रदम् सर्वं सर्वपतिं महेश्वरहरं मृत्युञ्जयं भावये वन्दे ईशानदेवाय नमस्तस्मै पिनाकिने आदिमध्यान्तरूपाय मृत्युनाशं करोतु मे नमस्तस्मै भगवते कैलासाचलवासिने नमो ब्रह्मेन्द्ररूपाय मृत्युञ्जय प्रसीद मे नमो विस्मर्करूपाय नमो ज्ञानस्वरूपिणे मृत्युं नाशयतामाशु मृत्युञ्जय प्रसीद मे त्र्यम्बकाय नमस्तुभ्यं पञ्चास्याय नमो नमः दोर्दण्डचापाय नमो मम मृत्युं विनाशय नमोर्धेन्दुस्वरूपाय नमो दिग्वसनाय च नमो भक्तार्तिहन्त्रे च मम मृत्युं विनाशय मृत्युञ्जयाष्टकं दिव्यं त्रिकाले यः पठेन्नरः अपमृत्युर्वृजेत् तस्य सत्यं सत्यं शिवाज्ञया अर्धरात्रे जपे नित्यं चतुरशी स्थितिसङ्ख्यया काले मृत्युर्विनश्येत अकालाल्पस्य का कथा आलस्येन प्रसङ्गेन श्रद्धाहीनेन चेतसा पठेद्यद्यप्यकालेषु ध्रुवं मृत्युं निवारये श्रीमहालिङ्गाष्टकम् महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकप्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहद्कुचाम्बासगितं मूकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वा जपेयकम् स्तोत्रात् श्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासश्च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यति यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेव ततु दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदम् स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभम् ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत् ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति
अनन्तम् अव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति विशिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे सङ्कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरारोगैः पीडितं कर्मबन्धने तावकस्त्वद्गतः प्राणस्त्वश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः श्रीमहामृत्युञ्जयाष्टकम् ॐ मृत्युञ्जय परेशान जगदामयनाशन तव ध्यानेन देवेश मृत्युं प्राप्तोऽपि जीवति पञ्चास्य दोर्दण्डदशाङ्घ्रिनेम दिनेश भालेन्दुयुतं गणेशैः वामाङ्गसंस्था गिरिजासमेतं वन्दे महामृत्युविनाशरूपं देवं मृत्युविनाशनं भयहरं साम्राज्यमुक्तिप्रदं नानाभूतगणान्वितं दिविपदैर्देवैः सदा सेवितम् अज्ञानान्धकनाशनं शुभकरं विद्यासु सौख्यप्रदं सर्वं सर्वपतिं महेश्वरहरं मृत्युञ्जयं भावये वन्दे ईशानदेवाय नमस्तस्मै पिनाकिने आदिमध्यान्तरूपाय मृत्युनाशं करोतु मे नमस्तस्मै भगवते कैलासाचलवासिने नमो ब्रह्मेन्द्ररूपाय मृत्युञ्जय प्रसीद मे नमो विस्मर्करूपाय नमो ज्ञानस्वरूपिणे मृत्युं नाशयतामाशु मृत्युञ्जय प्रसीद मे त्र्यम्बकाय नमस्तुभ्यं पञ्चास्याय नमो नमः दोर्दण्डचापाय नमो मम मृत्युं विनाशय नमोर्धेन्दुस्वरूपाय नमो दिग्वसनाय च नमो भक्तार्तिहन्त्रे च मम मृत्युं विनाशय मृत्युञ्जयाष्टकं दिव्यं त्रिकाले यः पठेन्नरः अपमृत्युर्वृजेत् तस्य सत्यं सत्यं शिवाज्ञया अर्धरात्रे जपेन्नित्यं चतुरशी स्थितिसङ्ख्यया काले मृत्युर्विनश्येत अकालाल्पस्य का कथा आलस्येनाप्रसङ्गेन श्रद्धाहीनेन चेतसा पठेद्यद्यप्यकालेषु ध्रुवं मृत्युं निवारये श्रीमहालिङ्गाष्टकम् महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं
काशीक्षेत्रसमानं च कैलासादधिकप्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम् बृहद्कुचाम्बासगितं मूकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम् प्रदक्षिणादश्वमेधं नमनात्वा जपेयकं स्तोत्रात् श्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासश्च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यति यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेव ततु दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभम् ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत् ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तम् अव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति विशिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे सङ्कष्टनाशनं
शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं। जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकस्त्वद्गतः प्राणस्त्वश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहामृत्युञ्जयाष्टकम्। ॐ मृत्युञ्जय परेशान जगदामय नाशन। तव ध्यानेन देवेश मृत्युं प्राप्तोऽपि जीवति। पञ्चास्य दोर्दण्डदशाङ्घ्रिनेम दिनेश भालेन्दुयुतं गणेशैः। वामाङ्गसंस्था गिरिजासमेतं वन्दे महामृत्युविनाशरूपं। देवं मृत्युविनाशनं भयहरं साम्राज्यमुक्तिप्रदं। नानाभूतगणान्वितं दिवि पदैर्देवैः सदा सेवितम्। अज्ञानान्धकनाशनं शुभकरं विद्यासु सौख्यप्रदं। सर्वं सर्वपतिं महेश्वरहरं मृत्युञ्जयं भावये। वन्दे ईशानदेवाय नमस्तस्मै पिनाकिने। आदिमध्यान्तरूपाय मृत्युनाशं करोतु मे। नमस्तस्मै भगवते कैलासाचलवासिने। नमो ब्रह्मेन्द्ररूपाय मृत्युञ्जय प्रसीद मे। नमो विस्मर्करूपाय नमो ज्ञानस्वरूपिणे। मृत्युं नाशयतामाशु मृत्युञ्जय प्रसीद मे। त्र्यम्बकाय नमस्तुभ्यं पञ्चास्याय नमो नमः। दोर्दण्डचापाय नमो मम मृत्युं विनाशय। नमोऽर्धेन्दुस्वरूपाय नमो दिग्वसनाय च। नमो भक्तार्तिहन्त्रे च मम मृत्युं विनाशय। मृत्युञ्जयाष्टकं दिव्यं त्रिकाले यः पठेन्नरः अपमृत्युर्वृजेत् तस्य सत्यं सत्यं शिवाज्ञया। अर्धरात्रे जपे नित्यं चतुरशी स्थितिसङ्ख्यया। काले मृत्युर्विनश्येत अकालाल्पस्य का कथा। आलस्येनाप्रसङ्गेन श्रद्धाहीनेन चेतसा पठेद्यद्यप्यकालेषु ध्रुवं मृत्युं निवारये। श्रीमहालिङ्गाष्टकम्। महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम्। ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम्। काशीक्षेत्रसमानं च कैलासादधिकप्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम्। बृहद्कुचाम्बासगितं मूकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम्। प्रदक्षिणादश्वमेधं नमनात्वा जपेयकं स्तोत्रात् श्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं। क्षेत्रवासश्च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यति। यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेव ततु। दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम्। महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभम्। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्छन्दः। श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं
नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तम् अव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। विशिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे सङ्कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धने तावकस्त्वद्गतः प्राणस्त्वश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहामृत्युञ्जयाष्टकम्। ॐ मृत्युञ्जय परेशान जगदामयनाशन तव ध्यानेन देवेश मृत्युं प्राप्तोऽपि जीवति। पञ्चास्य दोर्दण्डदशाङ्घ्रिनेम दिनेश भालेन्दुयुतं गणेशैः वामाङ्गसंस्था गिरिजासमेतं वन्दे महामृत्युविनाशरूपं देवं मृत्युविनाशनं भयहरं साम्राज्यमुक्तिप्रदं नानाभूतगणान्वितं दिविपदैर्देवैः सदा सेवितम्। अज्ञानान्धकनाशनं शुभकरं विद्यासु सौख्यप्रदं सर्वं सर्वपतिं महेश्वरहरं मृत्युञ्जयं भावये। वन्दे ईशानदेवाय नमस्तस्मै पिनाकिने आदिमध्यान्तरूपाय मृत्युनाशं करोतु मे। नमस्तस्मै भगवते कैलासाचलवासिने नमो ब्रह्मेन्द्ररूपाय मृत्युञ्जय प्रसीद मे। नमो विष्मर्करूपाय नमो ज्ञानस्वरूपिणे मृत्युं नाशयतामाशु मृत्युञ्जय प्रसीद मे। त्र्यम्बकाय नमस्तुभ्यं पञ्चास्याय नमो नमः।
दोर्दण्डचापाय नमो मम मृत्युं विनाशय। नमोऽर्धेन्दुस्वरूपाय नमो दिग्वसनाय च। नमो भक्तार्तिहन्त्रे च मम मृत्युं विनाशय। मृत्युञ्जयाष्टकं दिव्यं त्रिकाले यः पठेन्नरः अपमृत्युर्व्रजेत् तस्य सत्यं सत्यं शिवाज्ञया। अर्धरात्रे जपे नित्यं चतुरशी स्थितिसङ्ख्यया। काले मृत्युर्विनश्येत अकालाल्पस्य का कथा। आलस्येन प्रसङ्गेन श्रद्धाहीनेन चेतसा पठेद्यद्यप्यकालेषु ध्रुवं मृत्युं निवारये। श्रीमहालिङ्गाष्टकम्। महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम्। ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम्। काशीक्षेत्रसमानं च कैलासादधिकप्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम्। बृहद्कुचाम्बासगितं मूकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम्। प्रदक्षिणादश्वमेधं नमनात्वा जपेयकं स्तोत्रात् श्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं। क्षेत्रवासश्च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यति। यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्तः शतायुः सुखमेव ततु। दर्शनात् सर्वपापघ्नं नमनात् त्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम्। महालिङ्गाष्टकं स्तोत्रं कृतं कष्टघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभम्। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्छन्दः। श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तम् अव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। विशिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे सङ्कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकस्त्वद्गतः प्राणस्त्वश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहामृत्युञ्जयाष्टकम्। ॐ मृत्युञ्जय परेशान जगदामयनाशन तव ध्यानेन देवेश मृत्युं प्राप्तोऽपि जीवति। पञ्चास्य दोर्दण्डदशाङ्घ्रिनेम दिनेशभालेन्दुयुतं गणेशैः वामाङ्गसंस्था गिरिजासमेतं वन्दे महामृत्युविनाशरूपं देवं मृत्युविनाशनं भयहरं साम्राज्यमुक्तिप्रदं नानाभूतगणान्वितं दिविपदैर्देवैः सदा सेवितम्। अज्ञानान्धकनाशनं शुभकरं विद्यासु सौख्यप्रदं सर्वं सर्वपतिं महेश्वरहरं मृत्युञ्जयं भावये। वन्दे ईशानदेवाय नमस्तस्मै पिनाकिने आदिमध्यान्तरूपाय मृत्युनाशं करोतु मे। नमस्तस्मै भगवते कैलासाचलवासिने नमो ब्रह्मेन्द्ररूपाय मृत्युञ्जय प्रसीद मे। नमो विष्मर्करूपाय नमो ज्ञानस्वरूपिणे मृत्युं नाशयतामाशु मृत्युञ्जय प्रसीद मे। त्र्यम्बकाय नमस्तुभ्यं पञ्चास्याय नमो नमः। दोर्दण्डचापाय नमो मम मृत्युं विनाशय। नमोर्धेन्दुस्वरूपाय नमो दिग्वसनाय च नमो भक्तार्तिहन्त्रे च मम मृत्युं विनाशय। मृत्युञ्जयाष्टकं दिव्यं त्रिकाले यः पठेन्नरः अपमृत्युर्वृजेत् तस्य सत्यं सत्यं शिवाज्ञया। अर्धरात्रे जपे नित्यं चतुरशी स्थितिसङ्ख्यया काले मृत्युर्विनश्येत अकालाल्पस्य का कथा। आलस्येन प्रसङ्गेन श्रद्धाहीनेन चेतसा पठेद्यद्यप्यकालेषु ध्रुवं मृत्युं निवारये। श्रीमहालिङ्गाष्टकम्। महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहम्। ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहम्। काशीक्षेत्रसमानं च कैलासादधिकप्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहम्। बृहद्कुचाम्बासगितं मूकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहम्। प्रदक्षिणादश्वमेधं नमनात्वा जपेयकं स्तोत्रात् श्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं। क्षेत्रवासश्च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यति। यः प्रदोष महालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेव ततु। दर्शनात् सर्वपापघ्नं नमनात् वाञ्छितप्रदं
स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहम् महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभम्। ॐ अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुभ छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत् पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलित सर्वांगं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तम् अव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। विशिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे सङ्कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने तावकस्त्वद्गतः प्राणस्त्वश्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहामृत्युञ्जयाष्टकम्। ॐ मृत्युञ्जय परेशान जगदामयनाशन तव ध्यानेन देवेश मृत्युं प्राप्तोऽपि जीवति। पञ्चास्य दोर्दण्डदशाङ्घ्रिनेम दिनेश भालेन्दुयुतं गणेशैः
वामाङ्गसंस्था गिरिजासमेतं वन्दे महामृत्युविनाशरूपं देवं मृत्युविनाशनं भयहरं साम्राज्यमुक्तिप्रदं नानाभूतगणान्वितं दिविपदैर्देवैः सदा सेवितम् अज्ञानान्धकनाशनं शुभकरं विद्यासु सौख्यप्रदं सर्वं सर्वपतिं महेश्वरहरं मृत्युञ्जयं भावये वन्दे ईशानदेवाय नमस्तस्मै पिनाकिने आदिमध्यान्तरूपाय मृत्युनाशं करोतु मे नमस्तस्मै भगवते कैलासाचलवासिने नमो ब्रह्मेन्द्ररूपाय मृत्युञ्जय प्रसीद मे नमो विस्मर्करूपाय नमो ज्ञानस्वरूपिणे मृत्युं नाशयतामाशु मृत्युञ्जय प्रसीद मे त्र्यम्बकाय नमस्तुभ्यं पञ्चास्याय नमो नमः दोर्दण्डचापाय नमो मम मृत्युं विनाशय नमोऽर्धेन्दुस्वरूपाय नमो दिग्वसनाय च नमो भक्तार्तिहन्त्रे च मम मृत्युं विनाशय मृत्युञ्जयाष्टकं दिव्यं त्रिकाले यः पठेन्नरः अपमृत्युर्वृजेत् तस्य सत्यं सत्यं शिवाज्ञया अर्धरात्रे जपे नित्यं चतुरशी स्थितिसङ्ख्यया काले मृत्युर्विनश्येत अकालाल्पस्य का कथा आलस्येन प्रसङ्गेन श्रद्धाहीनेन चेतसा पठेद्यद्यप्यकालेषु ध्रुवं मृत्युं निवारये श्रीमहालिङ्गाष्टकम् महालिङ्गं महादेवं महेश्वरमुमापतिं साम्बं मध्यार्जुनेशं तं गुरुं देवं नतोऽस्म्यहं ज्योतिरूपं कृष्णरूपं सर्वरूपं जगत्पतिम् इष्टार्थसिद्धिदं शम्भुं महालिङ्गं नतोऽस्म्यहं काशीक्षेत्रसमानं च कैलासादधिकप्रियं शाश्वतस्थिरवासं च महालिङ्गं नतोऽस्म्यहं बृहद्कुचाम्बासगितं मूकाम्बा तपसा फलं गणाध्यक्षं षण्मुखं च महालिङ्गं नतोऽस्म्यहं प्रदक्षिणादश्वमेधं नमनात्वा जपेयकं स्तोत्रात् श्रीराजसूयाख्यं स्मरणात् मुक्तिदायकं क्षेत्रवासश्च निर्मुक्त तीर्थस्नानः सदा शुचि पञ्चाक्षरजपाश्चैव महालिङ्गं प्रतुष्यति यः प्रदोषमहालिङ्गं रुद्रजापात् प्रदोषयेत् स सर्वरोगनिर्मुक्त शतायुः सुखमेव ततु दर्शनात् सर्वपापघ्नं नमनात्वाञ्छितप्रदं स्मरणान् सर्वसायुज्यं महालिङ्गं नतोऽस्म्यहं महालिङ्गाष्टकं स्तोत्रं कृतं कष्टौघनाशनं महालिङ्गप्रेरितेन गोपालेन कृतं शुभम्।